श्रीमन्नारायणीयं एनबैरेणव दशकम् उषापरिणयमु नृगमहाराजुनकु शापविमुक्ति प्रद्युम्नो रोक्मिणे यः स खलु तव कला शम्बरेणाहृतस्तं हत्वारत्या सहाप्तो निजपुरमहरदृक्मिकन्याञ्च धन्यां त्वत्पुत्रोत्थानिरुद्धो गुणनिधिरवहद्रोचनां रुक्मिपौत्रीं तत्रोद्वाहे गतस्त्वं न्यवधिमुसलिना रुक्म्यपि द्यूतवैरात् बाणस्य सा बलिसुतस्य सहस्रबाहोः माहेश्वरस्य महिता दुहिता किलोषा त्वत्पौत्रमेन मनिरुद्धमदृष्टपूर्वं स्वप्नेऽनुभूय भगवन् विरहातुराभूत् योगिन्यतीव कुशला खलु चित्रलेखा तस्याः सखी विलिखति तरुणानशेषान् तत्रा निरुद्धमुषया विदितं निशायाम् आनेष्टयोगबलतो भवतो निकेतात् कन्यापुरे दयितया सुखमारमं तं चैनं कथं च न श्रीनारदोक्ततदुदन्तदुरन्तरोषैः त्वं तस्य शोणितपुरं यदुभिर्न्यरुन्धाः पुरीपालशैलप्रियदुहितृनाथोऽस्य भगवान् समं भूतव्रातैर्यदुबलमशङ्कं महाप्राणो बाणो झटिति युयुधानेन युयुधे गुहप्रद्युम्नेन त्वमपि पुरहंत्रा निरुद्धाशे शास्त्रे मुमुहुषितवास्त्रेण गिरिशे धृता भूता भीताः प्रमथकुलवीराः प्रमथिताः परास्कन्दत्स्कन्दः कुसुमशरबाणैश्च सचिवः सकुम्भाण्डो भाण्डं नवमिव बलेनाशु बिभिदे चापानां पञ्चशक्त्या प्रसभमुपगते छिन्नचापेथ बाणे व्यर्धे याते समेतु ज्वरपति ज्वरपतिरशनैरज्वरी त्वज्वरेण ज्ञानिस्तुत्वाथ धत्वा ध तव चरितजुषां विज्वरं स ज्वरोघात् प्रायो तज्जनवन्तोऽपि च बहुतमसारौद्रचेष्टा हि रौद्राः बाणं नानायुधोऽग्रं पुनरभिपतितं दर्पदोषाद्वितन्वन् निर्लूनाशेषदोषं सपदि शङ्करेणोपगीतः तद्वाचाशिष्टबाहुद्वितयमुभयतो निर्भयं तत्प्रियं तं मुक्त्वा तद्दत्तमानु निजपुरमगमः सहोषः मुहुस्तावच्चक्रं वरुणमजयो नन्दहरणी यमं बालानीतो दवदह पाने निलसखं विधिं वत्सस्ते यो गिरिशमिह बाणस्य समरे विभो विश्वोत्कर्षी तदयमवतारो जयति ते द्विजरुषा कृकलासवपुर्धरं नृग नृपं प्रतिवालयमापयन् నిజ జనే ద్విజ పాహిమాం ఉషా పరిణయము నుగ మహారాజునకు శాప విముక్తి అను ఎనభై రెండవ దశకం సమాప్తం నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద नारायण नारायण गोविन्द लक्ष्मी नारायण नारायण गोविन्द